श्रीमन्नारायणकवचम्। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या भुभुजे श्रियम्। भगवन् तन्ममाख्याहि वर्म नारायणात्मकम्। यथा तथायिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच ऋतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते। नारायणाख्यम् वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच दौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्याम् वाग्यतः शुचिः। नारायणमयम् वर्म सन्नहेद्भय आगते। दैवभूतात्मकर्मभ्यो नारायणमयः पुमान्। पादयोर्जानुनोरूर्वोः उदरे हृद्यथोरसि। मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासम् ततः कुर्याद्वादशाक्षरविद्यया। प्रणवादियकारान्तमङ्गुल्यङ्गुष्टपर्वसु न्यसेद्धृदयवोङ्कारम् विकारमनुमूर्धनि। षकारम् तु भ्रुवोर्मध्ये नकारम् शिखया दिशेत्। वेकारम् नेत्रयोर्युञ्ज्यात् नकारम् सर्वसन्धिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गम् फणन्तम् तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः। इत्यात्मानम् परम् ध्यायेत्। ध्येयम् षट्शक्तिभिर्युतम् विद्यातेजस्तपोमूर्तिम् इमम् मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षाम् न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे। दरारिचर्मासि गदेषु चाप पाशान् दधानोऽष्टगुणोऽष्टबाहुः। जले तु माम् रक्षतु मत्स्यमूर्तिर् यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याधिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः। विमुञ्चतो यस्य महाट्टहासम् दिशो विनेदुर्न्यपतम् च गर्भाः। रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराघः। रामोद्रिकूटेष्वत विप्रवासे स लक्ष्मणो व्यात् भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवात् हयशीर्षा माम् पथि देवहेळनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्माम् निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद्भयाद् वृषभो निर्जितात्मा। यज्ञश्च लोकादवताज्जनान्तात् बलो गणात् क्रोधवशादहीन्द्रः। द्वैपायनो भगवानप्रबोधात् बुद्धश्च पाखण्डगणात् प्रमादात्। कल्किः कलेः कालमलात् प्रपातु धर्मा